शुरू करिए। हाँ? ओम विश्वेशं सच्चिदानंदं वंदेहं योऽखिलं जगत् चरीकर्तिबरीभर्ति संजरीहर्ति लीलया वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। पुस्तकमस्ति भवतः समीपे? हाँ, बङ्गला चिन्ता नास्ति। सिद्धान्तकौमुद्याः पुस्तकमस्ति। पुस्तकमस्ति समेषां समीपम्। पुस्तकमस्ति वैयाकरण सिद्धांत कौमुदी। वैयाकरण सिद्धांत कौमुदी इति पुस्तकमस्ति। भवतः समीपे तु अस्ति। अस्य प्रथमः भागः। कः भागः? प्रथमः खण्डः स्वीकार्यः अस्ति। प्रथमः खण्डः। पुनः प्रकाशनं सम्यक् प्रकाशनं किमस्ति तर्हि मोतीलाल बनारसी दासः इति लिखन्तु। मोतीलाल बनारसी दासस्य प्रकाशनम् अस्ति। तेषां समीपे अस्ति तत् पुस्तकम्। सिद्धान्तकौमुदी प्रथमः खण्डः स्वीकार्यः अस्ति। तत्र बालमनोरमा व्याख्या अस्ति, पुनः तत्त्वबोधिनी व्याख्या अस्ति। पुनः बहुभिः स्थानैः तत् प्रकाशितम् अस्ति, किन्तु मोतीलाल बनारसी दासस्य उत्तमं प्रकाशनम् अस्ति। तत् स्वीकार्यम्। भवन्तः तु ग्रन्थालयात् स्वीकर्तुं शक्नुवन्ति, महाराजं वदन्ति चेत्। ततः अन्यथा टीसी ग्रन्थालये अपि स्यात्, अतः भवन्तः स्वीकर्तुं शक्नुवन्ति। तर्हि इदं पुस्तकम् आवश्यकमस्ति। अस्मिन्नेव पुस्तके संज्ञाप्रकरणम् अस्ति, परिभाषाप्रकरणम् अस्ति, पञ्चसन्धिप्रकरणम् अस्ति, पुनः कारकप्रकरणम् अस्ति। सिद्धान्तकौमुदी प्रथमखण्डः ग्राह्यः अस्ति। गतसत्रे अस्माभिः लघुकौमुदी पठिता आसीत्। तत्र भवन्तः तु नैव आसन्। अस्मिन् सत्रे सिद्धान्तकौमुदी अस्ति। तस्मात् इतः पूर्वं भवद्भिः व्याकरणस्य अध्ययनं विहितमस्ति। व्याकरणस्य अध्ययनं पूर्वं कृतमस्ति चेदेव इदं सम्यक्तया ज्ञातुं शक्यते। अन्यथा किञ्चित् अधिकः प्रयासः अपेक्षितः अस्ति। अस्माकं ये ग्रन्थकाराः सन्ति तेषां काचित् परम्परा अस्ति। ग्रन्थस्य आदौ ते
मंगलाचरणं कुर्वन्ति। एकं वाक्यमस्ति, मंगलादीनि मंगल मध्यानि मंगलांतानि च शास्त्राणि प्रथन्ते। मंगलादीनि मंगलमध्यानि मंगलांतानि च शास्त्राणि प्रथन्ते। वीर पुरुषाणि च भवन्ति। आयुष्मत् पुरुषाणि। मंगलादीनि मंगलमध्यानि मंगलांतानि च शास्त्राणि प्रथन्ते। वीरपुरुषाणि च भवन्ति आयुष्मत् पुरुषाणि। आयुष्मत् पुरुषाणि। अस्य वाक्यस्य अर्थः अस्ति मंगलादीनि। अत्र बहुव्रीहि समासः अस्ति। मंगलम आदि येषां तानि मंगलादीनि। येषां शास्त्राणां ग्रंथानां आदौ यदि मंगलम भवति तत्शास्त्रं मंगलादि शास्त्रम्। पुनः मंगल मध्यानि मंगलम मध्यम येषां तानि मंगल मध्यानि। अर्थात येषां शास्त्राणां मध्ये अपि मंगलम अस्ति। पुनः मंगलांतानि मंगलम अंतम येषां तानि मंगलांतानि। येषां शास्त्राणाम् अन्ते अपि मंगलम अस्ति तानि शास्त्राणि मंगलांतानि भवन्ति। अर्थात येषां शास्त्राणां ग्रंथानाम् आदौ मंगलम विद्यते, मध्ये मंगलम विद्यते, पुनः अन्ते मंगलम विद्यते, तानि शास्त्राणि प्रथन्ते। प्रथन्ते नाम लोके तेषां शास्त्राणां प्रसिद्धिः भवति। समाजे तेषां शास्त्राणां समादरः भवति। जनाः तानि शास्त्राणि पठन्ति। ये पठन्ति ते वीरपुरुषाणि भवन्ति। और पुनः आयुष्मत् पुरुषाणि भवन्ति। तेषां शास्त्राणां ये अध्येतारः सन्ति ते आयुष्मन्तः भवन्ति, वीराः भवन्ति। अतः अस्माकं संस्कृत शास्त्राणां ये प्रणेतारः सन्ति ते स्वग्रन्थस्य आदौ अपि मङ्गलं कुर्वन्ति, मध्ये अपि मङ्गलं कुर्वन्ति, पुनः अन्ते अपि मङ्गलं कुर्वन्ति।
सर्वत्रैव यथा वयं यदि सूत्रं पठामः, ब्रह्मसूत्रं पठामः चेत् प्रथमं सूत्रं किमस्ति? अथातो ब्रह्म जिज्ञासा। तत्र आदौ अथ शब्दः अस्ति। अथ शब्दः मङ्गलसूचकः अस्ति। यथा लोके भवद्भिः श्रुतं स्यात् अथवा दृष्टं स्यात्, कश्चित् जनः यदि कमपि कार्यं कर्तुं गच्छति तदा सा दधि भुक्त्वा गच्छति। दधि भोजनं मङ्गलसूचकं भवति। परीक्षां दातुं गच्छति चेत् सा गृहे दधि भुक्त्वा गच्छति। अथवा ग्रामेषु अस्ति, यदि भवान् कुत्रापि गच्छति, पुनः मार्गे काचित् महिला जले शिरसि जलकुम्भं संस्थाप्य गच्छति चेत् तद्दर्शनेन मङ्गलं भवति। इत्येन तत् कार्यं भवतां सिद्धं स्यात् इति सूचकं भवति। अतः पूर्णजलकुम्भदर्शनं, दध्यादिभक्षणं, तथैव यात्रां कर्तुं गच्छति चेत् शवदर्शनं मङ्गलसूचकं भवति। शवदर्शनम् अमङ्गलसूचकं नास्ति, मङ्गलसूचकमेव अस्ति। अतः दधि वस्तुतः क्षुधा निवृत्त्यर्थम् अस्ति, किन्तु तत् भक्षणेन मङ्गलम् अपि भवति। पूर्णजलकुम्भदर्शनेन मङ्गलं भवति। तथैव अथ शब्दः अपि तथैव अस्ति। अथ शब्दस्य उच्चारणमात्रेण मङ्गलं भवति। अथ शब्दस्य उच्चारणेन उच्चारणकर्तुः श्रोतुः मङ्गलं भवति। अतएव अस्माकं ग्रन्थेषु यदि पाठस्य आरम्भः भवति, अथ प्रथमोऽध्यायः, गीतां पठन्तु, अथ द्वितीयोऽध्यायः, अथ तृतीयोऽध्यायः, अथ शब्दस्य प्रयोगः क्रियते। तेन कार्यद्वयं भवति। अथ इत्यस्य अर्थः अस्ति प्रारभ्यते, और पुनः अथ शब्दस्य उच्चारणेनैव मङ्गलं भवति। यथा वयं ईश्वरनाम्नः उच्चारणं कुर्मः, जय माँ एवं उच्यते, जय ठाकुर, श्रीराम, राधे राधे एवं उच्चारणं क्रियते। तेषाम् उच्चारणेन मङ्गलं भवति। तथैव अथ शब्दः अस्ति। अतः सूत्रेषु अथातो ब्रह्म जिज्ञासा, मीमांसासूत्रं किमस्ति? अथातो धर्म जिज्ञासा। योगसूत्रं किमस्ति? अथ योगानुशासनम्। सर्वत्रैव अथ शब्दस्य प्रयोगः अस्ति। तेन यदा कश्चित् तं शास्त्रं पठति तर्हि आदौ एव सः अथ शब्दस्य उच्चारणं करोति, तेन तस्य मङ्गलं भवति। अन्यत्र पद्यमाध्यमेन मङ्गलं कुर्वन्ति। महाभाष्यस्य प्रथमं वाक्यमस्ति अथ शब्दानुशासनम्। अथ योगानुशासनम् इत्यस्य अर्थः अस्ति योगानुशासनं प्रारभ्यते। तर्हि तथैव वक्तुं शक्यमासीत् अथ शब्दस्य प्रयोगः कृतः, किं प्रयोजनं? तर्हि मङ्गलार्थमस्ति। मङ्गलस्य किं प्रयोजनमस्ति? मङ्गलस्य इदं प्रयोजनमस्ति, मङ्गलादीनि शास्त्राणि प्रथन्ते, मङ्गलमध्यानि शास्त्राणि प्रथन्ते, मङ्गलान्तानि च शास्त्राणि प्रथन्ते। अतएव प्रायः अस्माकं ग्रन्थेषु आदौ मध्ये अन्ते च मङ्गलं लभ्यते। सिद्धान्तकौमुद्यां
भट्टोजी दीक्षितेन त्रिषु अपि स्थलेषु मंगलम कृतमस्ति। सिद्धांत कौमुद्याः यथा प्रसिद्धि अस्ति तथा प्रसिद्धि अन्यस्य कस्यचित् ग्रंथस्य नास्ति, तथा अस्य शास्त्रस्य प्रसिद्धि अस्ति। कारणं त्रिषु अपि स्थलेषु भट्टोजी दीक्षितेन मंगलम विहितम् अस्ति। तस्मात् मंगलाचरणस्य परंपरा अस्ति। अतः आदौ ग्रंथकारः मंगलम लिखति। प्रसिद्धानि भवन्ति। भट्टोजी दीक्षितेन आदौ मध्ये अन्ते च मंगलम विहितमस्ति। तत्र तेषाम् आदिमंगलम अस्ति मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयम विरच्यते। इदम आदिमंगलम अस्ति। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयम विरच्यते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते। अस्य अर्थः अस्ति अन्वयः मया भट्टोजी दीक्षितेन मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च इयं वैयाकरण सिद्धांत कौमुदी विरच्यते। मया भट्टोजी दीक्षितेन मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च इयं
वैयाकरण सिद्धांत कौमुदी विरच्यते। मंगलपद्ये ग्रंथकर्तुः नाम्नः उल्लेखः नास्ति। कुत्रचिदपि भट्टोजीदीक्षितेन इति नास्ति, किन्तु अस्य ग्रन्थस्य कर्ता भट्टोजीदीक्षितः एव अस्ति। कारणम् अन्ते यदा ग्रन्थस्य समाप्तिः सञ्जाता तदा सा लिखति, भट्टोजीदीक्षितकृता सैषा सिद्धांत कौमुदी प्रीत्यै भूयात् भगवतोः भवानी विश्वनाथयोः। नाम ये लेखकाः सन्ति तेषु प्रायः एवमस्ति, केचन तथा सन्ति ते आदौ एव स्वनाम्नः उल्लेखं कुर्वन्ति, किन्तु नैके तथा सन्ति आदौ नाम्नः उल्लेखं न कुर्वन्ति, अन्ते यदा मंगलाचरणं कुर्वन्ति कार्यस्य समाप्त्यनन्तरं तदा ते स्वनाम्नः उल्लेखं कुर्वन्ति। एवं सः लेखकानां स्वभावः अस्ति। तस्मात् यदि कश्चित् वदति आदौ तु भट्टोजीदीक्षितस्य नाम्नः उल्लेखः नास्ति, किन्तु अन्तिमे तेन कृतमस्ति, तस्मात् कर्ता भट्टोजीदीक्षितः एव अस्ति। अन्तिमे मंगलपद्ये तेन स्वनाम्नः उल्लेखः कृतः अस्ति। तस्मात् मया भट्टोजीदीक्षितेन अन्तिमं मंगलाचरणमस्ति भट्टोजीदीक्षितकृता सैषा सिद्धांत कौमुदी प्रीत्यै भूयात् भगवतोः भवानी विश्वनाथयोः। अंतिमं मंगलपद्यमस्ति। तस्मात् कर्ता कः तर्हि भट्टोजीदीक्षितः एव अस्ति। विरच्यते इदं कर्मणि प्रयोगः अस्ति, तस्मात् कर्तृवाचकं पदं तृतीयान्तं भविष्यति। तर्हि मया भट्टोजीदीक्षितेन मुनित्रयं नमस्कृत्य, इदं यद् व्याकरणम् अस्ति अस्य अपरं नाम अस्ति त्रिमुनि व्याकरणम्। कारणं त्रयाणां मुनीनां कार्येणैव अस्य व्याकरणस्य संपूर्णता भवति। भगवता पाणिनिना सूत्राणि कृतानि, तस्मात् भगवान् पाणिनिः सूत्रकारः अस्ति। तदनन्तरं वररुचिना अथवा कात्यायनेन वार्तिकानि रचितानि, तस्मात् सः वार्तिककारः भवति। पुनः भगवता पतञ्जलिना भाष्यं कृतमस्ति, तस्मिन् भाष्ये सूत्राणामपि व्याख्यानम् अस्ति, वार्तिकानामपि व्याख्यानम् अस्ति। तेषु यदि न्यूनता अस्ति तर्हि तस्याः अपि परिहारः अस्ति। तस्मात् सूत्रकारः भगवान् पाणिनिः, वार्तिककारः भगवान् वररुचिः अथवा कात्यायनः और भाष्यकारः भगवान् पतञ्जलिः। एते त्रयः मुनयः सन्ति। एतेषां त्रयाणां कार्येणैव अस्य व्याकरणस्य संपूर्णता भवति। केवलं सूत्रम् अस्ति चेत् तेन संपूर्णं कार्यं न सिद्ध्यति, वार्तिकमात्रेणापि संपूर्णं कार्यं न सिद्ध्यति, किन्तु सूत्रं, वार्तिकं, भाष्यं त्रयाणाम् अध्ययनेनैव व्याकरणस्य संपूर्णं ज्ञानं भवति। तस्मात् पाणिनिव्याकरणम् इति उच्यते, किन्तु तस्य अपरमपि नाम अस्ति त्रिमुनिव्याकरणम्। तस्मात्
भट्टोजी दीक्षितः कमपि एकं न प्रणमति अपितु त्रयाणां कृते सः नमस्कारं करोति। तस्मात् मुनित्रयं नमस्कृत्य। पाणिनि, कात्यायन, पतंजलि रूपम मुनित्रयं नमस्कृत्य नमस्कारं विधाय। मुनित्रयं नमस्कृत्य आदौ नमस्कारः कृतः। तदनन्तरं तदुक्तिः परिभाव्य च, तदुक्तिः परिभाव्य च। तदुक्तिः इत्यस्य अर्थः अस्ति तस्य उक्तयः इति तदुक्तयः। अथ अधुना अधुना सारल्येन उच्यते मुनित्रयोक्तिः। उक्तिः इत्यस्य अर्थः अस्ति वचनं। मुनित्रय वचनानि। तदुक्तिः इत्यस्य कः अर्थः? मुनित्रय वचनानि। परिभाव्य इत्यस्य अर्थः अस्ति विचिन्त्य। मुनित्रय वचनानि विचिन्त्य सूत्राणां चिन्तनं कृतं, वार्तिकस्य चिन्तनं कृतं, भाष्यस्य च चिन्तनं कृतं। विचिन्त्य सम्यक् अध्ययनं कृत्वा, सम्यक् विवेचनं कृत्वा मुनित्रय वचनानि विचिन्त्य इयं वैयाकरण सिद्धांत कौमुदी विरच्यते। केवलं सूत्राणाम् अध्ययनं कृत्वा न लिखिता, वार्तिकानाम् अध्ययनं कृत्वा अपि न लिखिता, भाष्यमात्रस्य अध्ययनं कृत्वा अपि न लिखिता। कारणं भाष्ये सम्पूर्णसूत्राणि न सन्ति। अदेङ्गुणः इति सूत्रं भाष्ये नास्ति, किन्तु अत्र तु अदेङ्गुणः अपि अस्ति। तस्मात् त्रयाणाम् अपि मुनीनां यानि वचनानि सन्ति तेषां वचनानां सम्यक् परिशीलनं विधाय इयं वैयाकरणसिद्धान्तकौमुदी भट्टोजी दीक्षितेन रचिता। तस्मात् एका उक्ति अस्ति सिद्धान्तकौमुदी विषये, कौमुदी यदि आयाति वृथा भाष्ये परिश्रमः, कौमुदी यदि नायाति वृथा भाष्ये परिश्रमः। सिद्धांत कौमुद्याः अध्ययनं विना महाभाष्यं यदि कश्चित् पठति तर्हि तेन बोद्धुं न शक्यते। पुनः यदि सिद्धान्तकौमुदी सम्यक् रूपेण पठिता तर्हि भाष्याध्ययनस्य आवश्यकता नास्ति। भाष्यस्य यद्यत् कथनमस्ति, यः निष्कर्षः अस्ति, सः सर्वोऽपि निष्कर्षः भट्टोजी दीक्षितेन सिद्धान्तकौमुद्यां वर्णितः अस्ति। तस्मात् सर्वत्रैव पाठ्यक्रमेषु सिद्धान्तकौमुदी भवति। किन्तु नाम चतुर्षु खण्डेषु अयं ग्रन्थः विभक्तः अस्ति। सप्ताहेन मासेन वा अस्य अध्ययनं न सम्भवति। कालसाध्यमस्ति अध्ययनं, किन्तु यदि सम्यक् अध्ययनं करोति चेत् पुनः अन्यत्र गमनस्य तस्य आवश्यकता नास्ति। एकस्य ग्रन्थस्य यदि सम्यक् अध्ययनं कृतं तर्हि शब्दसाधुत्वविषये अन्यग्रन्थस्य आवश्यकता नास्ति। सहस्रपुस्तकानाम् आवश्यकता नास्ति। अन्यथा इदमपि पुस्तकं धातुरूपस्य प्रथम पुस्तकं पृथक् पुस्तकं, शब्दरूपाणां पृथक् पुस्तकं, तत्रापि अस्य प्रकाशनस्य भिन्नं, तस्य प्रकाशनस्य भिन्नं, एवं सहस्रं पुस्तकानि वयं स्थापयामः। तथापि मनसि सन्देहः तिष्ठति। किन्तु यदि एकं पुस्तकं
यदि वयं सम्यक् रूपेण पठामः, तस्य सम्यक् आलोचनं कुर्मः, अभ्यासं कुर्मः, तर्हि ग्रन्थान्तरस्य आवश्यकता नास्ति। शब्दसाधुत्व विषये इदं पुस्तकमस्ति। एवमेव अस्य इतोपि 3 पुस्तकानि सन्ति, 4 खण्डाः सन्ति। पुनः अत्र टीकाद्वयमस्ति, बालमनोरमा तत्त्वबोधिनी। एवं चतुर्णामपि खण्डानां यदि सम्यक् अध्ययनं कृतमस्ति चेत् सः छात्रः सर्वत्र अध्ययनं कर्तुं शक्नोति। काव्याध्ययने सः प्रवीणः भवितुम् अर्हति, अन्यथा तु सर्वत्र सन्देहाः तिष्ठन्ति। अतः भवन्तः सम्यक् रूपेण अध्ययनं कुर्वन्तु। तर्हि अयं मङ्गलपद्यस्य सरलार्थः अस्ति। मया भट्टोजीदीक्षितेन मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च इयं वैयाकरणसिद्धान्तकौमुदी विरच्यते। अत्र भट्टोजीदीक्षितेन एकः प्रयोगः कृतः अस्ति, मुनित्रयं नमस्कृत्य। मुनित्रयं प्रणम्य इत्यर्थः। मुनित्रयं प्रणम्य, मुनित्रयं नमस्कृत्य। कः अर्थः? मुनित्रयं नत्वा, मुनित्रयं नत्वा। लघुकौमुद्यां किम् अस्ति? नत्वा सरस्वतीं देवीम्, एवं प्रयोगः अस्ति। मुनित्रयं नत्वा। अयम् अर्थः अस्ति। एकः प्रयोगः अस्ति, स्वयंभुवे नमस्कृत्य। मुनित्रयं नमस्कृत्य पुनः स्वयंभुवे नमस्कृत्य। तर्हि मुनित्रयं नमस्कृत्य अयं प्रयोगः अत्र अस्ति। कुत्रचित् स्वयंभुवे नमस्कृत्य, अस्मिन् ग्रन्थे नाम एवमपि प्रयोगः भवति, स्वयंभुवे नमस्कृत्य। मया मुनित्रयाय नमस्कृत्य इति यदि प्रयोगः क्रियते चेत् कर्तुं शक्यते न वा? नाम मंगलपद्ये नाम अहं व्यवहारे मुनित्रयाय नमस्कृत्य अहं पाठयामि इति प्रयोगः कर्तुं शक्यते न वा? अथवा मुनित्रयं नमस्कृत्य मुनित्रयं नमस्कृत्य इति प्रयोगः साधुः
वा असाधु वा स्वयंभुवे नमस्कृत्य इति प्रयोगः साधु वा असाधु वा अथवा अयमपि प्रयोगः साधु सः अपि प्रयोगः साधु। अत्र कथम द्वितीया अस्ति तत्र कथम चतुर्थी विभक्ति अस्ति। अत्र पदम तो उभयत्र नमस्कृत्य इत्येव अस्ति। तद्योगे एकत्र द्वितीया अस्ति अपरत्र चतुर्थी अस्ति। तर्हि अत्र एवं व्यवस्था अस्ति। केवलं नमः पदम् अस्ति तदा नमः पदस्य प्रयोगे चतुर्थी विभक्तिः भवति। गुरवे नमः, हरये नमः, विष्णवे नमः, श्री राधा कृष्णाभ्यां नमः, सीतारामाभ्यां नमः, आचार्याय नमः। नमः पदस्य प्रयोगे चतुर्थी विभक्ति भवति, अन्या विभक्ति न भवति। सूत्रमस्ति नमः स्वस्ति स्वाहा स्वधालं वसड्योगाच्च एवं सूत्रमस्ति। तर्हि अत्र नमः पदम् अस्ति, नमस्कृत्य इत्यत्र नमः इति पदम् अस्ति न वा? तर्हि चतुर्थी भवेत्। मुनित्रयाय नमस्कृत्य इति प्रयोगः भवेत्, किन्तु अत्र तु द्वितीया अस्ति। द्वितीया कथम अस्ति? नमस्कार रूपा या क्रिया अस्ति तस्याः कर्म अस्ति मुनित्रय, अतः कर्मणि द्वितीया विभक्ति अस्ति। यथा मुनित्रयं नत्वा, नत्वा इत्यस्य अर्थः कः अस्ति? नमस्कारः इत्यर्थः। तर्हि नत्वा इत्यस्य यः अर्थः अस्ति स एव अर्थः नमस्कृत्य इत्यस्य अस्ति। एवं च यस्मै नमस्कारः विधीयते सः नमस्कारस्य कर्म भवति। एवं च कर्मणि का विभक्ति भवति? द्वितीया विभक्ति भवति। तस्मात् मुनित्रयं प्रणमति भट्टोजी दीक्षितः, मुनित्रयं नमस्करोति। तस्मात् मुनित्रय नमस्कारस्य कर्म अस्ति। तस्मात् कर्मणि द्वितीया इति सूत्रेण द्वितीया प्राप्ता अस्ति। पुनः नमः पदस्य प्रयोगः अस्ति, अतः नमः पदस्य प्रयोगे नमः स्वस्ति स्वाहा स्वधालं वषड्योगाच्च इति सूत्रेण चतुर्थी विभक्ति प्राप्ता अस्ति। किंतु भट्टोजी दीक्षितेन द्वितीया विभक्तेः प्रयोगः कृतः, चतुर्थी विभक्तेः प्रयोगः न कृतः। कुतः एवं व्यवस्था? तर्हि एका परिभाषा अस्ति, उपपद विभक्तेः कारक विभक्तिर बलीयसी। उपपद विभक्तेः कारक विभक्तिर बलीयसी। उपपद विभक्तेः कारक विभक्तिर बलीयसी।
भवद्भिः लघुकौमुद्याम् एकः प्रयोगः अस्ति मनोरथः। तत्र एकं सूत्रं पठितं स्यात् विप्रतिषेधे परं कार्यम्। यदि कस्मिंश्चित् प्रयोगे द्वयोः सूत्रयोः प्राप्तिः अस्ति तर्हि परं सूत्रं यद् भवति तद् बलवत् भवति, परं सूत्रमेव प्रवर्तते। तथैव कुत्रचित् उपपद विभक्तिः अपि प्राप्ता अस्ति, कारक विभक्तिः अपि प्राप्ता अस्ति, तर्हि विभक्तिद्वयं तु न सम्भवति, काचिदेका एव विभक्तिः भविष्यति। तर्हि का विभक्तिः भवेत्? तर्हि उपपद विभक्तिः अथ च कारक विभक्तिः इत्यनयोर्मध्ये कारक विभक्तिः बलीयसी अस्ति। एवं च यः बलवान् भवति स एव प्रवर्तते। कारक विभक्तिः बलवती अस्ति, तस्मात् कारक विभक्तिः एव भवति, उपपद विभक्तिः न भवति। अधुना प्रश्नः आगच्छति उपपद विभक्तिः का, कारक विभक्तिः का इति प्रश्नः आगच्छति। तर्हि भवन्तः कारकं पठन्तु, तत्र सूत्राणि पश्यन्तु। कति कारकाणि सन्ति? तर्हि 6 कारकाणि सन्ति। कर्ता, कर्म, करणं, संप्रदानम्, अपादानम्, अधिकरणम्। कारकेषु या विभक्तिः भवति सा कारक विभक्तिः इत्युच्यते। यथा कर्मणि द्वितीया इति सूत्रेण कर्म कारके द्वितीया विभक्तिः भवति। अतः कर्मणि द्वितीया इति सूत्रेण या द्वितीया विभक्तिः भवति सा कारक विभक्तिः अस्ति। कर्तृकरणयोस्तृतीया, अनेन सूत्रेण कर्तरि करणे च तृतीया विभक्तिः भवति। तस्मात् कर्तृकरणयोस्तृतीया इति सूत्रेण विधीयमाना या तृतीया विभक्ति सा कारक विभक्तिः अस्ति। संप्रदाने चतुर्थी, संप्रदाने अनेन सूत्रेण संप्रदाने कारके चतुर्थी विभक्तिः भवति। तस्मात् संप्रदाने चतुर्थी इति सूत्रेण विधीयमाना चतुर्थी विभक्तिः कारक विभक्तिः अस्ति। अपादाने पंचमी, अनेन अपादाने कारके पंचमी विभक्तिः भवति। तस्मात् अपादाने पंचमी इति सूत्रेण विधीयमाना पंचमी विभक्तिः कारक विभक्तिः अस्ति। तथैव सप्तम्यधिकरणे च, सप्तम्यधि अनेन सूत्रेण अधिकरणे कारके सप्तमी विभक्तिः भवति। अतः सप्तम्यधिकरणे च इति सूत्रेण विधीयमाना सप्तमी विभक्तिः कारक विभक्तिः अस्ति। एवं व्यवस्था अस्ति। अधुना चिन्तयन्तु, कर्मणि द्वितीया, अनेन सूत्रेण का विभक्तिः भवति? द्वितीया विभक्तिः भवति। अंतरातरेण युक्ते, एवं अपरं सूत्रमस्ति अंतरांतरेण युक्ते। अनेनापि सूत्रेण द्वितीया विभक्तिः भवति। पश्यन्तु, रामः ग्रामं गच्छति, रामः पुस्तकं पठति, छात्रः घटं पश्यति, सर्वत्र कर्मणि द्वितीया विभक्तिः अस्ति। अतः रामः ग्रामं गच्छति, अत्र या द्वितीया विभक्तिः अस्ति सा कारक विभक्तिः अस्ति। रामः पुस्तकं पठति, पुस्तकम् इत्यत्र द्वितीया विभक्तिः अस्ति, कर्मणि द्वितीया इत्यनेन द्वितीया विभक्तिः अस्ति।
सा कारक विभक्ति अस्ति। रामः घटं पश्यति, अत्र या द्वितीया विभक्ति अस्ति सा कारक विभक्ति अस्ति। कारणं कर्मणि द्वितीया इति सूत्रेण कर्म कारके द्वितीया विभक्ति अस्ति। तो कारक विभक्ति का भवति, कारके या विभक्ति भवति सा एव कारक विभक्ति इत्युच्यते। अंतरांतरेण युक्ते अनेनापि सूत्रेण द्वितीया विभक्ति भवति, किंतु कर्मणि भवति कर्तरि भवति इति किमपि नोक्तम्। अंतरा शब्दस्य योगः अस्ति अथवा अंतरेण शब्दस्य योगः अस्ति चेत् त्वां मां च अंतरा कश्चित् जनः अस्ति। त्वां मां च अंतरा हरिः अस्ति। त्वाम इत्यत्र द्वितीया विभक्ति अस्ति, माम इत्यत्र द्वितीया विभक्ति अस्ति, किंतु कर्मणि नास्ति। अंतरा शब्दस्य प्रयोग वशात् अत्र द्वितीया विभक्ति अस्ति। अत्र यदि कश्चित् पृच्छति त्वाम इत्यत्र द्वितीया विभक्ति अस्ति कस्मिन् अर्थे, तर्हि वयं वदिष्यामः कर्मणि, तर्हि तद् अशुद्धम् उत्तरम्। कर्मणि अत्र द्वितीया विभक्ति नास्ति, अंतरा शब्दस्य प्रयोगे द्वितीया विभक्ति भवति। तस्मात् इयं कारक विभक्ति नास्ति। उपपद विभक्ति अस्ति। उपपद विभक्ति कः भवति, समीपस्थ पदस्य प्रयोग वशात् या विभक्ति भवति सा उपपद विभक्ति इत्युच्यते। समीपस्थ पद निमित्तिका विभक्ति उपपद विभक्ति। समीपस्थ पद उपपद विभक्ति। समीपस्थ पद निमित्तिका विभक्ति ही उपपद विभक्ति। त्वां मां च अंतरा, अत्र समीपस्थं पदं किमस्ति, अंतरा। तत् कारणादेव त्वां माम् इत्यत्र द्वितीया विभक्ति अस्ति। तस्मात् त्वाम् इत्यत्र या द्वितीया सः समीपस्थ अंतरा पद निमित्तिका अस्ति। तस्मात् त्वां माम् इत्यत्र या द्वितीया विभक्ति अस्ति सा उपपद विभक्ति अस्ति। किंतु रामः घटं पश्यति, घटम् इत्यत्र या द्वितीया विभक्ति अस्ति सा कारक विभक्ति अस्ति। कारक विभक्तेः परिभाषा अस्ति कारकार्थिका विभक्ति ही कारक विभक्ति। कारकार्थिका विभक्ति ही
कारक विभक्ति ही समीपस्थ पद निमित्तिका विभक्ति ही उपपद विभक्ति पद विभक्ति कारकार्थिका विभक्ति ही कारक विभक्ति ही समीपस्थ पद निमित्तिका विभक्ति ही उपपद विभक्ति। रामः घटं पश्यति अत्र द्वितीया विभक्ति कारकार्थिका अस्ति, कर्म कारकम तस्य अर्थः अस्ति, किंतु त्वां मां च अंतरा हरिः अस्ति इत्यत्र त्वाम इत्यत्र या द्वितीया विभक्ति तस्याः अर्थः कर्म नास्ति। माम इत्यत्र या द्वितीया विभक्ति तस्याः अर्थः कर्म नास्ति, किंतु अंतरा पदस्य प्रयोग वशाद् अस्ति। अतः घटं पश्यति इत्यत्र द्वितीया विभक्ति कारक विभक्ति अस्ति, किंतु त्वां मां च अंतरः हरिः अस्ति अत्र या द्वितीया विभक्ति सा उपपद विभक्ति अस्ति। एवमेव पश्यन्तु, यानेन गच्छति यानेन गच्छति अत्र यानेन इत्यत्र करणे अर्थे तृतीया विभक्ति अस्ति, कर्तृकरणयोस्तृतीया इति सूत्रेण तृतीया विभक्ति अस्ति। तस्मात् यानेन इत्यत्र या तृतीया विभक्ति सा कारक विभक्ति अस्ति, किंतु पुत्रेण सह पिता गच्छति पुत्रेण सह पिता गच्छति पुत्रेण इत्यत्र या तृतीया विभक्ति सा कारक विभक्ति नास्ति, उपपद विभक्ति अस्ति। कारणं सह पदस्य प्रयोग वशाद् अस्ति। सह युक्ते प्रधाने इति सूत्रेण सहयोगे तृतीया विभक्ति भवति। सह कर्तरि करणे संप्रदाने अपादाने अधिकरणे नास्ति, केवलं यदि सह शब्दस्य प्रयोगः अस्ति चेत् तृतीया विभक्ति भवति। अतः पुत्रेण सह पिता गच्छति अस्मिन् वाक्ये पुत्रेण इत्यत्र या तृतीया विभक्ति सा उपपद विभक्ति अस्ति, किंतु यानेन गच्छति नेत्राभ्यां पश्यति घटेन जलम नयति इत्यादौ करणकारके तृतीया विभक्ति अस्ति। अतः यानेन गच्छति इत्यत्र कारक विभक्ति अस्ति, किंतु पुत्रेण सह पिता गच्छति इत्यत्र उपपद विभक्ति अस्ति। तृतीया कस्मिंश्चित् प्रयोगे कारक विभक्ति भवितुम् अर्हति, कस्मिंश्चित् प्रयोगे उपपद विभक्ति भवितुम् अर्हति। एवमेव पश्यन्तु, विप्राय धनं ददाति विप्राय विप्राय इत्यत्र संप्रदाने अर्थे चतुर्थी विभक्ति अस्ति। विप्राय धनं ददाति अत्र संप्रदाने अर्थे चतुर्थी विभक्ति अस्ति, चतुर्थी संप्रदाने इति सूत्रेण। किंतु विप्राय नमः इत्यत्र नमः पदस्य योगे चतुर्थी विभक्ति अस्ति। तस्मात् विप्राय ददाति इत्यत्र कारक विभक्ति अस्ति, किंतु विप्राय नमः अत्र उपपद विभक्ति अस्ति। अधुना पश्यन्तु,
ग्रामात् आगच्छति अथवा पर्वतात् पतति, पर्वतात् पतति। पर्वते पर्वतात् इत्यत्र या पंचमी विभक्ति अस्ति, सा कारक विभक्ति अस्ति। अपादाने पंचमी इति सूत्रेण अस्ति। किंतु पर्वतात् भिन्नः वृक्षः, पर्वतात् भिन्नः वृक्षः। अस्मिन् वाक्ये पर्वतात् इत्यत्र या पंचमी विभक्ति अस्ति, सा उपपद विभक्ति अस्ति। कारणं भिन्न शब्दस्य प्रयोगे अस्ति। अन्यारादितरर्थे दिक्शब्दांचोत्तर पदा जाहि युक्ते इति सूत्रमस्ति, तेन भिन्न शब्दस्य योगे पंचमी विभक्तिः भवति। तथैव ग्रामे वसति, ग्रामे वसति। कूपे जलम अस्ति। अत्र अधिकरणे कारके सप्तम्यधिकरणे च इति सूत्रेण सप्तमी विभक्तिः अस्ति, तस्मात् सा कारक विभक्तिः अस्ति। किंतु मातरी साधु, मातरी साधु, पूजायां कुशलः, मातरी साधु इत्यत्र साधु शब्दस्य प्रयोगे मातरी इत्यत्र सप्तमी विभक्तिः अस्ति। अधिकरणे कारके सप्तमी विभक्तिः नास्ति। अतः मातरी साधु पूजायां कुशलः, अत्र या सप्तमी विभक्तिः अस्ति, सा उपपद विभक्तिः अस्ति। तर्हि सप्तविभक्तयः सन्ति। प्रथमा, द्वितीया, तृतीया, चतुर्थी, पंचमी, षष्ठी, सप्तमी। सर्वाः अपि कारक विभक्तयः सन्ति, सर्वाः अपि उपपद विभक्तयः सन्ति। कस्मिंश्चित् प्रयोगे प्रथमा कारक विभक्ति भवितुमर्हति, कस्मिंश्चित् प्रयोगे उपपद विभक्ति भवितुमर्हति, कस्मिंश्चित् प्रयोगे द्वितीया कारक विभक्ति भवितुमर्हति, कस्मिंश्चित् प्रयोगे उपपद विभक्ति भवितुमर्हति। तस्मात् कुत्र कारक विभक्ति अस्ति, कुत्र उपपद विभक्ति अस्ति इति प्रयोगेण ज्ञेयम्। यदि कस्मिंश्चित् कारके अस्ति, कर्तरि, कर्मणि, संप्रदाने, अपादाने, अधिकरणे, करणे यदि काचित् विभक्ति अस्ति चेत् सा कारक विभक्ति। यदि एतेषु अर्थेषु नास्ति चेत् उपपद विभक्ति। ठीक है। अधुना मुनित्रयं नमस्कृत्य इत्यत्र मुनित्रय इत्यस्मात् शब्दात् कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्ति प्राप्ता अस्ति, तस्मात् सा कारक विभक्ति अस्ति। और नमः पदस्य प्रयोगे नमः स्वस्ति स्वाहा स्वधालं वसड्योगाच्च इति सूत्रेण या चतुर्थी विभक्ति प्राप्ता अस्ति, सा उपपद विभक्ति अस्ति। अधुना द्वितीया वा भवेत् चतुर्थी वा भवेत्, तदा उपपद विभक्तेः कारक विभक्तिर बलीयसी। कारक विभक्ति बलवती भवति, तस्मात् द्वितीया विभक्ति बलवती अस्ति, तस्मात् सा एव भवति, चतुर्थी न भवति। मुनित्रयं नमस्कृत्य। अतः यदि कश्चित् पृच्छति चतुर्थी कुतः न नमः पदस्य प्रयोगः अस्ति चेत् तर्हि वक्तव्यम् अवश्यं चतुर्थी विभक्तेः प्राप्तिः अस्ति, किन्तु अत्र द्वितीया विभक्तिः बाधिका अस्ति, अतः अत्र द्वितीया भवति, चतुर्थी न भवति। तर्हि स्वयंभुवे नमस्कृत्य इत्यत्र कथं चतुर्थी? तर्हि स्वयंभुवे नमस्कृत्य इत्यत्र नमः पदस्य प्रयोगे चतुर्थी विभक्तिः नास्ति।
स्वयंभुवे नमस्कृत्य इत्यत्र नमः स्वस्ति स्वाहा स्वधालं वसड्योगाच्च इति सूत्रेण चतुर्थी विभक्ति नास्ति। तर्हि केन सूत्रेण चतुर्थी विभक्ति अस्ति? क्रियार्थोपपदस्य च कर्मणि स्थानिनः क्रियार्थोपपदस्य च कर्मणि स्थानिनः पुनः कर्मणि द्वितीया। क्रियार्थोपपदस्य च कर्मणि स्थानिनः इति सूत्रेण कर्मणि चतुर्थी भवति। पुनः कर्मणि द्वितीया इति सूत्रेण कर्मणि द्वितीया विभक्तिः भवति। तस्मात् अनेन या चतुर्थी भवति सा अपि कारक विभक्तिः अस्ति, अनेन या द्वितीया भवति सा अपि कारक विभक्तिः अस्ति। किंतु कदा चतुर्थी भवति कदा द्वितीया भवति इत्यनयोर्मध्ये भेदः अस्ति। स्वयंभुवे नमस्कृत्य इत्यस्य अर्थः अस्ति स्वयंभुवम् अनुकूलयितुं नमस्कृत्य। स्वयंभुवम् नमस्कृत्य, स्वयंभुवम् अनुकूलयितुं नमस्कृत्य। और मुनित्रयम् नमस्कृत इत्यस्य अर्थः अस्ति मुनित्रयम् नत्वा। अनुकूलयितुम् इति अर्थः तत्र प्रविष्टः अस्ति, किन्तु वाचक शब्दस्य प्रयोगः नास्ति। अभी समझ लीजिए, मुनित्रयम् नमस्कृत्य अयमपि प्रयोगः साधु, मुनित्रयाय नमस्कृत्य अयमपि प्रयोगः साधु। यदि भवतां मनसि अर्थः अस्ति मुनित्रयम् अनुकूलयितुं नमस्कृत्य तदा चतुर्थी भविष्यति। मुनित्रयं नत्वा इत्येव अर्थः अस्ति चेत् द्वितीया भविष्यति। अनेन सूत्रेण तदा अनेन सूत्रेण द्वितीया। इदं सूत्रं किं वदति? यदा तुमुनन्तः यः शब्दः अस्ति तस्य अप्रयोगः अस्ति किन्तु अर्थः गम्यमानः अस्ति चेत् चतुर्थी भवति। अनुकूलयितुम् इति तुमुनन्तः शब्दः अस्ति न वा? तुमुनन्तस्य शब्दस्य अप्रयोगे सति यदि तदर्थः गम्यमानः अस्ति चेत् चतुर्थी भवति। यदि तुमुनन्तस्य अर्थः तुमुनन्तस्य शब्दस्य प्रयोगोऽपि नास्ति तस्य अर्थः अपि अपेक्षितः नास्ति तदा द्वितीया भवति। अतः यदि स्वयंभुवे नमस्कृत इति प्रयोगः तदा अयम् अर्थः कर्तव्यः। यदि द्वितीयान्त प्रयोगः अस्ति तर्हि सः अर्थः कर्तव्यः। समझ में आया? प्रयोग दौ अपि प्रयोगौ विपक्षा अर्थस्य विवक्षा अस्ति। एवं चिन्तयन्तु वयं स्मः, भवान् अस्ति चिन्तयतु, कश्चित् आचार्यः रुष्टः अस्ति, अतः भवान् इच्छति यत् सः
क्रोधं त्यजतु मयि प्रसन्नः भवतु इति धिया भवान् आचार्यम् अनुकूलयितुम् आचार्यस्य क्रोधस्य निवारणाय आचार्यम् अनुकूलयितुं नमति तदा आचार्याय नमस्कृत्य इति प्रयोगः भविष्यति। आचार्यः कुपितः नास्ति एवं नास्ति तथापि आचार्याय प्रणामस्तु कर्तव्यः तदा आचार्यं नमस्कृत्य। आचार्यम् अनुकूलयितुं नमस्कृत्य इत्यर्थः यदि विवक्षितः तदा आचार्याय नमस्कृत्य इति प्रयोगः कर्तव्यः। आचार्यं नत्वा इत्येव अर्थः विवक्षितः, अनुकूलयितुम् इत्यर्थः न विवक्षितः तदा द्वितीय आचार्यं नमस्कृत्य। तस्मात् देवान् नमस्करोति देवेभ्यः नमस्करोति। देवान् नमस्करोति इत्यस्य अर्थः देवान् नमस्करोति इत्येव, किन्तु देवेभ्यः नमस्करोति इत्यस्य अर्थः अस्ति देवान् प्रसादयितुं नमस्कृत्य नमस्करोति, देवान् प्रसादयितुं नमस्करोति, अनुकूलयितुं नमस्करोति। हाँ कर्म कारकम अस्ति, कर्म अस्ति, कर्तुरीप्सित तमं कर्म। हाँ अनेन कर्मणि एव चतुर्थी भवति, अनेन कर्मणि द्वितीया भवति, किन्तु अयम् अर्थः अस्ति चेत् चतुर्थी, अयम् अर्थः नास्ति चेत् द्वितीया। मुनित्रय नमः इति न, मुनित्रयाय नमः। नमः केवलस्य नमः इत्यस्य प्रयोगः अस्ति चेत् तु चतुर्थी एव भविष्यति, किन्तु नमस्कृत्य इत्यस्य प्रयोगः अस्ति चेत् द्वितीया अपि सम्भवति चतुर्थी अपि सम्भवति। देवेभ्यः नमः इत्येव प्रयोगः भविष्यति, किन्तु देवान् नमस्करोति और देवेभ्यः नमस्करोति उभयथापि भविष्यति, किन्तु नम केवलस्य नमः शब्दस्य प्रयोगः अस्ति चेत् तु प्रश्नः एव नास्ति। अतः भट्टोजीदीक्षितेन मुनित्रयं नमस्कृत्य इत्यस्य स्थाने मुनित्रयाय नमस्कृत्य एवमपि प्रयोगः कर्तुं शक्यते, किन्तु यथा इष्टम्। अधुना तु वक्तुः इच्छा अस्ति, सः कमर्थम् इच्छति। भट्टोजीदीक्षितः मुनित्रयं नत्वा इत्येव अर्थं प्रतिपादयितुम् इच्छति, मुनित्रयम् अनुकूलयितुं नत्वा इत्यर्थं प्रतिपादयितुं नेच्छति। तस्मात् सा द्वितीया विभक्तेः प्रयोगं कृतवान्। ठीक है। अतः अत्र किंतु अनेन या चतुर्थी विभक्ति अस्ति सा कारक विभक्ति अस्ति, कर्मणि भवति। अनेन या द्वितीया विभक्ति अस्ति सा कारक विभक्ति अस्ति। एतस्मात् इदं सूत्रं परम् अस्ति। अतः अनयोः युगपत् प्राप्ति भविष्यति चेत् क्रियार्थोपपदस्य च कर्मणि स्थानिना इत्येव सूत्रं प्रवर्तते। तस्मात् तत्र चतुर्थी अस्ति, अत्र द्वितीया अस्ति। तत्र द्वितीया कर्तुं शक्यते, अत्र चतुर्थी कर्तुं शक्यते, किन्तु अर्थः भिन्नः भविष्यति। स्वयं भुवं नत्वा इत्येव अर्थः यदि विवक्षितः तर्हि द्वितीया भविष्यति स्वयं भुवं नमस्कृत्य। मुनित्रयम् अनुकूलयितुं नमस्कृत्य इति अर्थः यदि विवक्षितः तर्हि अत्र चतुर्थी भविष्यति मुनित्रयाय नमस्कृत्य। तस्मात् प्रयोगानुसारं विभक्ति प्रयोगः अस्ति
यथा अर्थः विवक्षितः तथा विभक्ति प्रयोगः भवितुमर्हति। मुनित्रयं नत्वा इत्येवार्थः भट्टोजी दीक्षितस्य विवक्षितः अस्ति, तस्मात् सा द्वितीया विभक्तेः प्रयोगं कृतवान्। ठीक है। अधुना प्रयोगः अस्ति तदुक्तिः परिभाव्य च। तदुक्तिः परिभाव्य च। तदुक्तिः इत्यत्र षष्ठी तत्पुरुषः अस्ति। तस्य उक्तयः इति तदुक्तयः ताः तदुक्तिः। तस्य उक्तयः इति तदुक्तयः। अस्यैव द्वितीया बहुवचने प्रयोगः अस्ति तदुक्तिः। तस्य इति पदस्य अर्थः अस्ति मुनित्रयस्य। तदुक्तिः इति द्वितीया बहुवचनम् अस्ति। परिभाव्य इति शब्दस्य द्वौ अर्थौ स्तः। परिभाव्य इत्यस्य एकः अर्थः अस्ति तिरस्कृत्य, पुनः अपरः अर्थः अस्ति विचिन्त्य। अत्र कः अर्थः इष्टः? तर्हि भट्टोजी दीक्षितेन मुनित्रयस्य उक्तीनां तिरस्कारः न कृतः, अपि तु तेषाम् उपरि विचारः कृतः अस्ति। अतः अत्र प्रसङ्गवशात् परिभाव्य इत्यस्य विचिन्त्य इत्यर्थः विवक्षितः अस्ति। अतः मुनित्रय वचनानि विचिन्त्य तदुक्तिः परिभाव्य च। मुनित्रयं नमस्कृत्य मुनित्रयं नत्वा मुनित्रयोक्तिः विचिन्त्य च ततः परमस्ति इयं वैयाकरण सिद्धांत कौमुदी। इयं वैयाकरण सिद्धांत कौमुदी। तर्हि इदं शब्दः समीपस्थ वस्तुनः परामर्शकः भवति। अयं छात्रः इदं पुस्तकम् अंगुल्या यस्य निर्देशः कर्तुं शक्यते। अंगुली निर्देशः यत्र संभवति तदर्थमेव इदं शब्दस्य प्रयोगः भवति। कश्चित् छात्रः गृहे अस्ति, अयं छात्रः तस्मै वक्तुं शक्यते वा? समीपे एव यः छात्रः उपविष्टः अस्ति तस्मै अयं छात्रः पठति, अयं छात्रः न पठति। किन्तु गृहे यः छात्रः अस्ति तस्मै अयं छात्रः पठति इति वक्तुं न शक्यते, सः छात्रः पठति इति प्रयोगः क्रियते। तर्हि इदं शब्देन विद्यमानस्य वस्तुनः एव परामर्शः भवति, समीपस्थपनः। किन्तु अधुना तो भट्टोजी दीक्षितः मंगलाचरणं करोति, अधुना सिद्धान्तकौमुदी नास्ति। तर्हि इयं सिद्धान्तकौमुदी इयं शब्देन कथं व्यवहारः कृतः? तर्हि
यद्यपि बहिः सिद्धान्तकौमुदी अधुना नास्ति, किन्तु बुद्धिस्था तु अस्ति। कश्चिदपि जनः कमपि कार्यं करोति चेत् आदौ तस्य बुद्धौ परिकल्पनं करोति, तदनन्तरमेव बहिः प्रकाशयति। मयैव पाठनीयम् अस्ति, तर्हि मया कथं पाठनीयं, केन क्रमेण पाठनीयं, तत्सर्वमपि विचिन्त्य आगन्तव्यम्। यद्होरात्रयं मया इदं पाठनीयम् अस्ति, एवमेव पुस्तकं नैव दृष्टं, यदि अहं पुस्तकम् अदृष्ट्वा एव आगच्छामि चेत् कथं होरात्रयं पाठयितुं शक्नोमि, अथवा कः पाठयितुं शक्नोति? साक्षात् गत्वा यदि एवं करिष्यति तर्हि यत्किमपि वदिष्यति। तस्मात् कश्चित् कुत्रापि भाषणं दातुं गच्छति, तर्हि सः तस्मिन् विषये विचिन्त्य गच्छति, तदा एव तत्र गत्वा भाषणं ददाति। यदि अविचिन्त्य गमिष्यति तर्हि विषयः भिन्नः भविष्यति, भाषणं भिन्नं दास्यति। तर्हि आदौ बुद्धौ परिकल्पनं कर्तव्यं, तदनन्तरमेव तस्य बहिः प्रकाशनं सम्भवति। तस्मात् भट्टोजीदीक्षितेन बुद्धौ सिद्धान्तकौमुदी कल्पिता एव अस्ति। तस्मात् इयं बुद्धिस्था या सिद्धान्तकौमुदी अस्ति तामेव रचयामि, ग्रन्थरूपेण लिखामि। तस्मात् भट्टोजीदीक्षितस्य समीपस्था एव अस्ति सिद्धान्तकौमुदी बुद्धौ। तस्मात् इदं शब्देन तस्य परामर्शः कृतः, तेन कश्चित् क्लेशः नास्ति। इयं वैयाकरण सिद्धांत कौमुदी। वैयाकरण सिद्धांत कौमुदी अत्र समासः अस्ति। वैयाकरणानां सिद्धान्ताः इति वैयाकरण सिद्धान्ताः वैयाकरण सिद्धान्तानां कौमुदी इति वैयाकरण सिद्धांत कौमुदी। सिद्धांत कौमुदी वैयाकरण सिद्धान्तानां कौमुदी इति वैयाकरण सिद्धांत कौमुदी। विरच्यते इत्यस्य च लिख्यते इत्यर्थः। एवंच मया भट्टोजीदीक्षितेन मुनित्रयं नत्वा मुनित्रय वचनानि विचिन्त्य इयं बुद्धिस्था वैयाकरण सिद्धांत कौमुदी लिख्यते इति मंगल पद्यार्थ। अधुना 15 क्षणात्मकः विरामः अस्ति। भवन्तः जलादिकं पातुं शक्नुवन्ति।